गुरुरेव गतिः गुरुमेव भजे गुरुणैव सहास्मि नमो गुरवे न गुरोः परमं शिशुरस्मि गुरोर्मतिरस्ति गुरौ मम पाहि गुरो श्रीशैलेशदयापात्रं धीभक्त्यादिगुणार्णवं यतीन्द्रप्रवणं वन्दे रम्यजामातरं मुनिं लक्ष्मीनाथसमारम्भां नाथयामुनमध्यमाम् अस्मदाचार्यपर्यन्तां वन्दे गुरुपरम्पराम् वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभ अविघ्नं कुरु मे देव सर्वकार्येषु सर्वदा शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिं सन्निधिं क्रियात् हयग्रीव हयग्रीव हयग्रीवेति यो वदेत् तस्य निस्सरते वाणी जह्नुकन्या प्रवाहवत् विना वेङ्कटेशं ननाथो ननाथः सदा वेङ्कटेशं स्मरामि स्मरामि हरे वेङ्कटेश प्रसीद प्रसीद प्रियं वेङ्कटेश प्रयच्छ प्रयच्छ असाध्यसाधक स्वामिन् असाध्यं तव किं वद रामदूतदया सिन्धो मत्कार्यं साधय प्रभो वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम् राम राम राम. Welcome to all of you. Swagatam. This is our 20th class of Vishnu, chanting Vishnu, learning to chant Vishnu Sahasranama Stotram. Swagatam to all of you. My sincere salutations to all the elderly scholars, elderly people who are there in this journey with us. And dhanyavadaha. Thank you to all of you for making for today's class. I have a small announcement before we start today's class. As we announced that in the last class also, the next two classes, which is 16th July and 23rd July, will be practice sessions, and the syllabus for that is shloka number 33. Yugadikrit Digavartaha. From there, shloka number 74. That's where we will end the class today. Manojavastirtakaraha. That's the last shloka. From 33 to 74, practice sessions for next two classes. As most of you will know, we did the first practice of all the dhyana shlokas starting from Shuklam Baradaram till Chayayam. We did one practice session, and then from Vishwam Vishnu Shatkaro till 32nd shloka we did one practice session. This will be our third practice session that we will do. Next, the fourth will be from 75 to 108, which will be at the end of the 1000 namas of Vishnu. So that's where we will do it. So next two classes will be practice sessions. So with that, what I also want to do is I guess in the last class, last two shlokas, we went little faster. So I want to repeat those two shlokas. And then we have 6 new shlokas. Just to ensure that we learn all the shlokas, we will do the class little differently today. We will not chant, we will chant only the dhyana shlokas, and then we will directly go to the new shlokas today, only for today, and then we will come back depending on the what the time is, time availability at the class. Okay, thank you. With that, I invite Ishu. प्रारम्भं कर्तुं शक्यते. ॐ ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये नारायणं नमस्कृत्य नरं चैव नरोत्तमं देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत् अथ ध्यानम् क्षीरोदन्वत्प्रदेशे शुचिमणिविलसत्सैकते मौक्तिकानां मालाक्लृप्तासनस्थस्फटिकमणिनिभैर्मौक्तिकैर्मण्डिताङ्गः शुभ्रैरभ्रैरुदभ्रैरुपरिविरचितैर्मुक्तपीयूषवर्षैः
आनन्दीनः पुनीयादरिनलिनगदा शङ्खपाणिर्मुकुन्दः भूः पादौ यस्य नाभिर्व्यतसुरनिलश्चन्द्रसूर्यौ च नेत्रे कर्णावाशाः शिरोद्यौर्मुखमपि दहनो यस्य वास्तेयमब्धिः अन्तस्थं यस्य विश्वं सुनननखगो भोगिगन्धर्वदैत्यैः चित्रं रम्यते तं त्रिभुवनवपुषं विष्णुमीशं नमामि। ॐ नमो भगवते वासुदेवाय। शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभाङ्गम् लक्ष्मीकान्तं कमलनयनं योगिहृद्ध्यानगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् मेघश्यामं पीतकौशेयवासं श्रीवत्साङ्कं कौस्तुभोद्भासिताङ्गं पुण्योपेतं पुण्डरीकायताक्षं विष्णुं वन्दे सर्वलोकैकनाथम् नमः समस्तभूतानाम् आदिभूताय भूभृते अनेकरूपरूपाय विष्णवे प्रभविष्णवे सशङ्खचक्रं सकिरीटकुण्डलं सपीतवस्त्रं सरसीरुहेक्षणं सहारवक्षस्थलशोभिकौस्तुभं नमामि विष्णुं शिरसा चतुर्भुजम् छायायां पारिजातस्य हेमसिंहासनोपरि आसीनमम्बुदश्याममायताक्षमलङ्कृतम् चन्द्राननं चतुर्बाहुं श्रीवत्साङ्कितवक्षसं रुक्मिणी सत्यभामाभ्यां सहितं कृष्णमाश्रये। विश्वं विष्णुर्वषट्कारः भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावः भूतात्मा भूतभावनः. So with that we will go to the shloka where we stopped last week. Yes. So this is the 67th shloka we had missed. And then, of course, I taught from the different text, but we will learn it again just to ensure that all of us know the shloka better. Rashmi. उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः अनीशः शाश्वतस्थिरः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः भूषयो भूषणो भूतिः विशोकः शोकनाशनः विशोकः शोकनाशनः विशोकः शोकनाशनः. As I did in the last class, let us note in this shloka, Udirnaha sarvatas chakshuhu, visarga followed by sakara, Udirnas sarvatas chakshuhu. Anishaha shashvataha, Anisha shashvataha, visarga followed by shakara. Then sthiraha, tha is mahaprana there, sthiraha. In the second line, Bhushayo, Bha is Mahaprana, Bhushano, again Bha is Mahaprana, Bhutihi. There are three Mahapranas in one pada, Bhushayo, Bhushano, Bhutihi. Then Vishokaha, Visarga followed by Shakara, Vishoka Shokanashana. Please note this while chanting this shloka. Udirna sarvataschkshuhu anishasyashvatasthiraha. उदीर्णः सर्वतश्चक्षुः
अनेशः शाश्वतस्थिरः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिः विशोकः शोकनाशनः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उत्तमम् ऊर्मि अर्चिष्मानर्चितः कुम्भः अर्चिष्मानर्चितः कुम्भः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः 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 Let us to note in this shloka archishma shakara there. We usually tend to say archishma, so just note the shakara there. Archishma narchitah visarga followed by kakara. Archishma narchitah kumbha. Note that. And then bha is mahaprana, kumbha. Vishuddhatma, dha is mahaprana. Vishodhanaha, again dha is mahaprana. In the second line, aniruddha, aniruddho, dha is mahaprana. Pratiratha, aprathirataha, tha is mahaprana. Aniruddho pratiratha. Note these letters while chanting this shloka. अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः इषु कालनेमिनिहावीरः कालनेमिनिहा वीरः कालनेमिनिहा
शौरिः शूरजनेश्वरः शौरिः शूरजनेश्वरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः केशवः केशिहा हरिः केशवः केशिहा हरिः Mainly there are two places where you have to note. In the first line, Shaurihi Shura Janeshwaraha, Shaurish Shura Janeshwaraha. And in the second line, Keshava Keshiharihi, Keshavaha Keshiha, Keshava Keshiha. These are the main ones that you need to note. But of course, there are other things. Trilokatma, we should be pronouncing Tri correctly. Ta and Ra, again Trilokeshaha. These are the things that you need to note while chanting the shloka. कालनेमिनिः वीरः शौरिः शूरजनेश्वरः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कालनेमिनिः वीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः उत्तमम् रश्मि कामदेवः कामपालः कामदेवः कामपालः कामदेवः कामपालः कामीकान्तः कृतागमः कामीकान्तः कृतागमः कामीकान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः अनिर्देश्य वपुर्विष्णुः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः वीरोऽनन्तो धनञ्जयः वीरोऽनन्तो धनञ्जयः places that need to know in this shloka. Kamadevah Kamapalah, Visarga followed by Kakara, Kamadevah Kamapalah. In the second pada, Kami Kantah Kritagamaha, Kantah Visarga followed by Kantah Kritagamaha. And in the second line, Dhananjaya, Dha is Mahaprana. Please note this while chanting this specific shloka. कामदेवः कामपालः कामीकान्तः कृतागमः कामदेवः कामपालः कामीकान्तः कृतागमः कामदेवः कामपालः कामीकान्तः कृतागमः
अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः Tamam. One more thing to note in this shloka is Anirdeshya Vapuhu Vishnuhu. Vapur Vishnuhu. We have to say the Rakara there clearly. Anirdeshya Vapur Vishnuhu. Please note that also. Kamadevah Kamapalaha Kami Kantah Kritagamaha Anirdeshya Vapur Vishnuhu Viro Nanto Dhananjayah. Rashmi? अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः संपूर्ण श्लोकम कामदेवः कामपालः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः कामदेवः कामपालः कामी कान्तः कृतागमः अनिर्देश्य वपुर्विष्णुः वीरोऽनन्तो धनञ्जयः तमम उर्मी ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्म ब्रह्म विवर्धनः ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मज्ञो ब्राह्मणप्रियः. Okay, this we have repeated in the previous places also where Brahma is come. There are many questions whether it is Brahma or Brahma. Different people say it. There are different. Both the versions are there are different. Both the versions are chanted by different people. But we are following what we have learned from our guru and from our elders. So we are saying Brahmanyo. Some people also say Brahmanyo. But we will in this class we will learn we'll chant it as Brahmanyo Brahma. That's how we will chant. Other things that we need to note in this shloka is Brahma Vivardhana. Dha is Mahaprana. That's the only Mahaprana or the Visarga that I can see here when we split the shloka. Otherwise, there are others too. Note these things while chanting this shloka. Brahmanyo Brahma Krit Brahma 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 Vivardhana. ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः
ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मण्यो ब्राह्मण ब्रह्मण्यो ब्राह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः ब्रह्मण्यो ब्रह्मकृत् ब्रह्मा ब्रह्म ब्रह्म विवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः उत्तमम् इषु महाक्रमो महाकर्मा महाक्रमो महाकर्मा महाक्रमो महाकर्मा महातेजा महोरगः महातेजा महोरगः महातेजा महोरगः महाक्रतुर्महायज्वा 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 महायज्ञो महाहविः महायज्ञो महाहविः महायज्ञो महाहविः. While we have not highlighted any of the letters here, things to note: Mahakramo, Kra, Ka, Ra, and Ra. Similarly, in the second line, Mahakratur, Mahakratuhu, Mahayajva, Mahakratur, Mahayajva. So you have Kra, you have to say Ka, Ra, Mahakratur, Maha. Again, Rakara should come there. Mahakratur, Mahayajva. So please note these things. महाक्रमो महाकर्मा महातेजा महोरगः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः. Next is Urmi, sorry, Rashmi. Stavyastav priyastotram स्तव्यस्तव प्रियस्तोत्रम् स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः स्तुतिस्तोतारणप्रियः स्तुतिस्तोतारणप्रियः
पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पुण्यकीर्तिरनामयः पुण्यकीर्तिरनामयः. The first line is filled with visarga and sakara. Please note in all the places. Stavyah, stavapriyah, stavya, stavapriyah. Visarga followed by sakara there. Again in the next, yeah, stavyapriyah stotram, stavapriya stotram. Stutihi stota, stutis stota. Purnaha purayita, purnah purayita. Please note these things. स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः. इदानीं ऊर्मि वा मनोजवस्तीर्थकरः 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 वसुरेतावसुप्रदः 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 वसुप्रदो वासुदेवः वसुप्रदो वासुदेवः वसुप्रदो वासुदेवः वसुर्वसुमना हविः वसुर्वसुमना हविः वसुर्वसुमना हविः. In this shloka, Tirthakaraha, Tha is Mahaprana, only one Mahaprana, otherwise comparatively easier shloka in terms of the pronunciation. So we'll see that again. Manojavastirthakaraha Vasureta Vasupradaha मनोजवस्तीर्थकरः वसुरेतावसुप्रदः मनोजवस्तीर्थकरः वसुरेतावसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः वसुप्रदो वासुदेवः वसुर्वसुमना हविः वसुप्रदो वासुदेवः वसुर्वसुमना हविः. मनोजवस्तीर्थकरः वसुरेता वसुप्रदः
प्रदो वासुदेवः वसुर्वसुमना हविः मनोजवस्तीर्थकरः वसुरेतावसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः मनोजवस्तीर्थकरः वसुरेतावसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः. So with that we will stop here in terms of the new shlokas. With this 74th shloka we have covered 700 names of out of 1000 names of Vishnu Sahasranama. In fact 703 Vasudevaha is the 700th name. After that 3 more names, 703 we have covered. So as I said in the beginning, next 2 classes will be a practice session from 33rd shloka to 74th shloka, which is what we have covered. Now just to revise all the shlokas from 33rd to 74, what we will do now is we will chant all the shlokas starting from 33. Yes, here from Yugadikrit Digavartha till 74. I will chant once, and Amogha will do the Anucharanam. So we'll do the chant once so that when you're practicing for the next shloka, you can hear this recording and kind of practice. So one more request is, while I'm teaching, while we are chanting now, you can also chant so that we revise the entire syllabus for the next class. Amogha. युगादिकृद्युगावर्तः नैकमायो महाशनः अदृश्यो व्यक्तरूपश्च सहस्रजिदनन्तजित् युगादिकृत्युगावर्तः नैकमायो महाशनः अदृश्योऽव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः इष्टो विशिष्टः शिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रतितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः अच्युतः प्रथितः प्राणः प्राणदो वासवानुजः अपान्निधिरधिष्ठानम् अप्रमत्तः प्रतिष्ठितः स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः स्कन्दस्कन्दधरो धुर्यः वरदो वायुवाहनः वासुदेवो बृहद्भानुः आदिदेवः पुरन्दरः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः अशोकस्तारणस्तारः शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभोरविन्दाक्षः
पद्मगर्भः शरीरभृत् महर्दिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः पद्मनाभोरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्वृद्धो वृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः अतुलः शरभो भीमः समयज्ञो हविर्हरिः सर्वलक्षणलक्षण्यः लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः विक्षरो रोहितो मार्गः हेतुर्दामोदरः सहः महीधरो महाभागः वेगवानमिताशनः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः उद्भवः क्षोभणो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायो व्यवस्थानः संस्थानस्थानदो ध्रुवः परर्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः व्यवसायोऽप्यवस्थानः संस्थानस्थानदो ध्रुवः परद्धिः परमस्पष्टः तुष्टः पुष्टः शुभेक्षणः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः रामो विरामो विरतः मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठः धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः वैकुण्ठः पुरुषः प्राणः प्राणदः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्नः व्याप्तो वायुरधोक्षजः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः ऋतुः सुदर्शनः कालः परमेष्ठी परिग्रहः उग्रः संवत्सरो दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरस्थाणुः प्रमाणं बीजमव्ययम् अर्थोऽनर्थो महाकोशः महाभोगो महाधनः विस्तारस्थावरस्थाणुः
स्थाणुः प्रमाणं बीजमव्ययम् अर्थो नर्थो महाकोशः महाभोगो महाधनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः अनिर्विण्णस्थविष्ठो भूः धर्मयूपो महामखः नक्षत्रनेमिर्नक्षत्री क्षमः क्षामः समीहनः यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् यज्ञ इज्यो महेज्यश्च क्रतुः सत्रं सताङ्गतिः सर्पदर्शी विमुक्तात्मा सर्वज्ञो ज्ञानमुत्तमम् सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरो जितक्रोधः वीरबाहुर्विदारणः सुव्रतः सुमुखः सूक्ष्मः सुघोषः सुखदः सुहृत् मनोहरोचितक्रोधः वीरबाहुर्विदारणः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः स्वापनस्ववशो व्यापी नैकात्मा नैककर्मकृत् वत्सरो वत्सलो वत्सी रत्नगर्भो धनेश्वरः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः धर्मगुब्धर्मकृद्धर्मी सदसत्क्षरमक्षरम् अविज्ञाता सहस्रांशुः विधाता कृतलक्षणः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः गभस्तिनेमिः सत्त्वस्थः सिंहो भूतमहेश्वरः आदिदेवो महादेवः देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यः पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धः दाशार्हः सात्वतां पतिः सोमपोमृतपः सोमः पुरुजित्पुरुषत्तमः विनयो जयः सत्यसन्धः
दाशार्हः सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भो निधिरनन्तात्मा महोदधिशयोऽन्तकः जीवो विनयिता साक्षी मुकुन्दोमितविक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयोऽन्तकः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः अजो महार्हः स्वाभाव्यः जितामित्रः प्रमोदनः आनन्दो नन्दनो नन्दः सत्यधर्मा त्रिविक्रमः महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महर्षिः कपिलाचार्यः कृतज्ञो मेदिनीपतिः त्रिपदस्त्रिदशाध्यक्षः महाशृङ्गः कृतान्तकृत् महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः महावराहो गोविन्दः सुषेणः कनकाङ्गदी गुह्यो गभीरो गहनः गुप्तश्चक्रगदाधरः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः वेधास्वाङ्गोजितः कृष्णः दृढः सङ्कर्षणोच्युतः वरुणो वारुणो वृक्षः पुष्कराक्षो महामनाः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः भगवान् भगः नन्दी वनमाली हलायुधः आदित्यो ज्योतिरादित्यः सहिष्णुर्गतिसत्तमः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासः वाचस्पतिरयो निजः सुधन्वा खण्डपरशुः दारुणो द्रविणप्रदः दिवस्पृक्सर्वदृग्व्यासः वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणम् त्रिसामासामगः साम निर्वाणं भेषजं भिषक् सन्न्यासकृच्छमः शान्तः निष्ठा शान्तिः परायणम् शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता
वृषभाक्षो वृषप्रियः शुभाङ्गः शान्तिदः स्रष्टा कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः अनिवर्ती निवृत्तात्मा संक्षेप्ता क्षेमकृच्छिवः श्रीवत्सवक्षा श्रीवासः श्रीपतिः श्रीमतां वरः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः श्रीदः श्रीशः श्रीनिवासः श्रीनिधिः श्रीविभावनः श्रीधरः श्रीकरः श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षस्वङ्गः शतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः स्वक्षस्वङ्गः शतानन्दः नन्दिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिश्छिन्न संशयः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः उदीर्णः सर्वतश्चक्षुः अनीशः शाश्वतस्थिरः भूषयो भूषणो भूतिः विशोकः शोकनाशनः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः अर्चिष्मानर्चितः कुम्भः विशुद्धात्मा विशोधनः अनिरुद्धो प्रतिरथः प्रद्युम्नोमितविक्रमः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कालनेमिनिहावीरः शौरिः शूरजनेश्वरः त्रिलोकात्मा त्रिलोकेशः केशवः केशिहा हरिः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः कामदेवः कामपालः कामीकान्तः कृतागमः अनिर्देश्यवपुर्विष्णुः वीरोऽनन्तो धनञ्जयः ब्रह्मण्यो ब्रह्मकृद्ब्रह्म ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद्ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः
ब्रह्मण्यो ब्रह्मकृद् ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्रह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्म महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः महाक्रमो महाकर्मा महातेजा महोरगः महाक्रतुर्महायज्वा महायज्ञो महाहविः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः स्तव्यस्तव प्रियस्तोत्रम् स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्यः पुण्यकीर्तिरनामयः मनोजवस्तीर्थकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमनाहविः मनोजवस्तीर्थकरः वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमनाहविः Tamam. So next week, please practice the shlokas from 33 to 74 and come. So next week also, what we will do is we will do the dhyana shlokas and immediately start with the practice session. We will not have the chanting by the panelists of the shlokas, so that more and more people get the chance for chanting. I know today also we got little delayed by 3 more minutes. As always, the request is please chant Vishnu Sahasranama every day at your home. If you are not able to chant, please listen to Vishnu Sahasranama. That itself will remove the kantaka that has come to the world today. With that, we will end today's class. Next class will be practice session. Please practice and come. Feel free to write to me if you have any doubts in the pronunciation or in the class. My email ID is itirajan.vyoma@gmail.com. It is there in all the slides. And please refer to the recordings which will be uploaded at the earliest. Please to refer back to the shlokas and learn the shlokas. And next week we'll meet again. Lokaha samastaha sukhino bhavantu. Ram Ram Ram.